कात्यायनाय विद्महे शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते। कल्पमानं प्रकल्पमानमुपकल्प्यं श्रीदेवपदीयराजत्सम्भोदं भवदा चित्रकेतुप्रभानाभान् संवहान ज्योतिष्काकस्तेजस्वानाथवक्रस्यमन्नभितमन्नो रोदना लोकास्तवस्ताः सुखिनो भवन्तु। ईश्वरानुग्रह प्रसादति नमस्करोमि कात्यायनाय विद्महे शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते। कल्पमानं प्रकल्पमानमुपकल्प्यं श्रीदेवपदीयराजत्सम्भोदं भवदा चित्रकेतुप्रभानाभान् संवहान ज्योतिष्काकस्तेजस्वानाथवक्रस्यमन्नभितमन्नो रोदना लोकास्तवस्ताः सुखिनो भवन्तु। ईश्वरानुग्रह प्रसादति नमस्करोमि कात्यायनाय विद्महे शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते। कल्पमानं प्रकल्पमानमुपकल्प्यं श्रीदेवपदीयराजत्सम्भोदं भवदा चित्रकेतुप्रभानाभान् संवहान ज्योतिष्काकस्तेजस्वानाथवक्रस्यमन्नभितमन्नो रोदना लोकास्तवस्ताः सुखिनो भवन्तु। ईश्वरानुग्रह प्रसादति नमस्करोमि कात्यायनाय विद्महे शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते। कल्पमानं प्रकल्पमानमुपकल्प्यं श्रीदेवपदीयराजत्सम्भोदं भवदा चित्रकेतुप्रभानाभान् संवहान ज्योतिष्काकस्तेजस्वानाथवक्रस्यमन्नभितमन्नो रोदना लोकास्तवस्ताः सुखिनो भवन्तु। ईश्वरानुग्रह प्रसादति ज्येष्ठाय नमस्तेष्टाय नमोर्गाय नमःकालाय नमःकलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय कल्याणोत्सवनहायितः कार्षीवलब्धगानेन वृषभेन इदामहे नन्दिकेतनौ सम्पूज्य ज्येष्ठाय नमस्तेष्टाय नमोर्गाय नमःकालाय नमःकलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः स्वरबोधमनाय नमो मनोन्मनाय नमः।
ज्ञानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म सातल्यम् लोकाः समस्ताः ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमः मनोन्मनाय नमः ज्ञानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म सातल्यम् लोकाः समस्ताः ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमः मनोन्मनाय नमः ज्ञानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म सातल्यम् लोकाः समस्ताः ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमः मनोन्मनाय नमः ज्ञानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म सातल्यम् लोकाः समस्ताः ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमः मनोन्मनाय नमः ज्ञानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म सातल्यम् लोकाः समस्ताः ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमः मनोन्मनाय नमः ज्ञानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म सातल्यम् लोकाः समस्ताः